श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रम् अकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अभिकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायनो उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरस्सान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेर्रचन्नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वयः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतं सुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयन्तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतं सुद्भवो भानुरिति बीजं देवकीनन्दनस्रष्टेति शक्तिः उद्भवः ख्यवणो देव इति परममन्त्रः शङ्खभृन्नन्दिकी चक्रीति कीलकं सरङ्गधन्वागदाधर इत्यस्त्रं रथाङ्गपाणिरक्ष्यभ्य इति नेत्रं त्रिसामासामगस्सामेति कवचम् आनन्दः परमब्रह्मेति योनिः ऋतुस्सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं क्षीरोधन्वत् प्रदेशे शुचिमणिव्यसत्सैकते मौक्तिकानां माला क्लिप्ता सनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरुविरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भुक्पादो यस्य नाभिर्व्यदसुरनीलचन्द्रसूर्यौ च नेत्रे कर्णावासाः शिरदौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्ययैः चित्रं रम्यते तं त्रिभुवनविपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं
वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमं बुद्धश्यामम् आयताक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणीसत्यभामाभ्यां सहितं कृष्णमाश्रये अथ स्तोत्रम् ॐ विश्वं विष्णुर्वषट्कार भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भाव भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्ष महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेय हृषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्तोष्टास्तविष्टस्थविरोध्रुवः अग्राह्यः शाश्वतः कृष्ण लोहिताख्यः प्रतर्दनः प्रभूतस्त्रिकुब्धामः पवित्रं मङ्गलं परम् ईशानप्राणदप्राण ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तम दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमनः सत्य समात्मा संमित समः अमोघ पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्र बहुशिरा विभ्रुर्विश्वयोनि शुचिस्रवः अमृतशाश्वतोस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रवामन प्रांशुरमोघः शुचिरुज्जितः अतीन्द्रसंग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सतङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दो मनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभः प्रजापतिः अमृतिः सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणशस्त्र विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्भि वाचस्पतिरुदारधिः अग्रनिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अवर्तनो निभृतात्मा संभृत सम्प्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असंख्येय प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्र वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजोदितिधर प्रकाशात्मा प्रतापनः रिद्धस्पष्टाक्षरो मन्त्रश्चन्द्रासुर्भास्करद्युतिः अमृतां सुद्भवो भानुः सुरेश्वरः औषधं जगतस्येतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत् युगावर्तो नैको मायो महासनः अदृश्य व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राण प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमात प्रतिष्ठितः स्कन्द स्कन्दधरो धूर्य वरदो वायुवाहनः वासुदेव बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तार शूर सौरिर्जनेश्वरः अनुकूल सतावर्त पद्मी पद्म
निवेक्षणः पद्मनाभोरविन्दाख्य पद्मगर्भशरीरभृत् महर्धिरिद्धवृद्धात्मा महाक्ष गरुडध्वजः अतुलस्सरभो भीमसमयज्ञहविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् अमितासनः उद्भवः ख्यवनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसाय व्यवस्थान संस्थान स्थानदो ध्रुवः परद्धि परमस्पष्टस्तुष्टपुष्टः सुवेक्षणः रामो विरामो वीरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठपुरुषप्राण प्राणदप्राणवपृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधक्षजः ऋतुर्सुदर्शनः काल परमेष्टि परिग्रहः उग्रसंवत्सरो दक्ष विश्राम विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वीर्णस्थविष्टो भूर्धर्मयूपमहामखः नक्षत्रनेमिर्नक्षत्रिक्षमः क्षामः समीहनः यज्ञयुज्यमहेजश्च क्रतुः शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञ ज्ञानमुत्तमं सुब्रत सुमुख सूक्ष्म सुख सुखदश्रुत मनोहर जित क्रोध वीर बाहुर्विदारणः स्वापन स्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वश्चि रत्नगर्भो धनेश्वरः धर्मो गुप्धर्म कुद्धर्मि सदसत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो भूत महेश्वरः आदिदेवो महादेवो देवेश देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञान गम्य पुरातनः शरीरभूत भृद्भोक्ता कपीन्द्र भूरि दक्षिणः सोमोपमृत पस्सोम पुरुजित् पुरुषोत्तमः विनय सत्यसन्धो दशा हर्षत्वतां पतिः जीवो विनयिता साक्षी मुकुन्दमित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयन्तकः अजो महाहर्षाभाव्य जित मित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्य धर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञ मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्द सुषेणः कनकाङ्गदिः गुह्यो गभीरो गहन गुप्तश्चक्र गदाधरः वेदास्वाङ्गोजितः कृष्ण दृढ संकर्षणच्युतः वरुणो वारुणो वृक्ष पुष्कराक्ष महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्य ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर दारुण द्रविणप्रदः दिवस्पृक्सर्वदिग्व्यास वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभांग शांति दस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्ष वृषप्रियः अनिर्वर्ति निवृत्तात्मा संख्येप्ताख्यमकृच्छिवः श्रीवत्सवक्ष्या श्रीवास श्रीपति श्रीमताम्बरः श्रीध श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकोत्रयाश्रयः स्वक्ष सोङ्गसतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्न सर्वतश्चक्षुरनिश शाश्वतो स्थिरः भूषयभूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानः चितः कुम्भ विशुद्धात्मा विशोधनः अनिरुद्ध प्रतिरथ प्रद्युम्नमित विक्रमः कालनेमि निहावीर शौरिशूर जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्य ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञ महाहविः स्तभ्यस्तभप्रिय स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपुरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्बुद्धि सत्परायणः शूरसेन यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एको नैकस्सवः किं एतत्पदम् अनुत्तमं लोकबन्धुर्लोकनाथ माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्ग वराङ्गश्चन्दनाङ्गदिः वीरः विषमो शून्य घृताशीरचलश्चलः अमानिमानदो मान्य लोको स्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषदितिधर सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो व्यग्र नैक शृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जय दुरतिक्रमः दुर्लभ दुर्गमो दुर्गो दूरावासो दुरारिहा शुभाङ्गलोको सारङ्ग स्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकाय
कर्मा कृतागमः उद्भवः सुन्दरः सुन्दरत्ननाभः सुलोचनः अर्को वाजसन शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जनः पावनो नीलः अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः नग्रधोदुम्बरः स्वतश्चाणुरन्ध्रनिषूदनः सहर्षार्चिः सप्तजीवः सप्तैधा सप्तवाहनः अमृतिरनघोचिन्त्य भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलगुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वान् सवंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमश्रमणः ख्यामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दम इतादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तहूत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विघ्नः सदामर्षि लोकाधिष्ठान् अमद्भुतः सनातनः तमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरन्ध्रः कुण्डली चक्री विक्रमयुर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षिणः ख्यामिणाम्बरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्य दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जनो नो जन जन्मादि भीमो भीम पराक्रमः आधार नीलयो धाता पुष्पहास प्रजागरः उद्धर्ग सत्पथाचार प्राणद प्राणवप्पणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञ यज्ञपतिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञ यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्य मन्नाद एव च आत्मयोनि स्वयं जात वैखानः सामगायनः देवकीनन्दनः स्रष्टाखिति सपापनाशनः शङ्खबृन्नन्दकी चक्री सार्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्री सर्वप्रहरणायुधो ओन्नम इति वनमाली गदी सांगी शंखी चक्री चनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी सांगी शंखी चक्री चनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी सांगी शंखी चक्री चनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्री वासुदेव विरक्षतु ओन्नम इति दङ्कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रिय विजयी भवेत् वैश्यधन समृद्धः स्यात् क्षुद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् अवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान् यस्सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यस्य प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रिय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीयं तेजश्च विन्दति भवत्यरोगद्युतिमान् बलरूपगुणान्वितः रोगार्थमुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्यासु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयन्नैवोपजायते इमं स्तवम् अधीयान श्रद्धा भक्ति समन्वितः युज्येतात्म सुखख्यान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च माश्चर्यं न लोभो नाशुभामति भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे दौसश्चन्द्रार्क नक्षत्रा खङ्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वं सयक्ष्यो रोगराक्षसं जगद्वेषो वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागम नामाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः
ऋषयः देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदन् जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एकविष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगत्प्रभुमव्ययं भजन्ति ये पुष्कराक्ष्यन् न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालक्ष्य पद्मनाभसुरोत्तम भक्तानाम् अनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमस्तुते श्रीवासुदेव नमस्तुत ॐ नमः इति पार्वती उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वराननो नमः इति ब्रह्मोवाच नमस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ना मे पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे ॐ नमः इति संजय उवाच यत्र योगेश्वरः कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताः विषण्णाः शिथिलाश्च भीताः घोरेषु व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्रहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणो नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षम्यस्व पुरुषोत्तम सर्वश्रीकृष्णार्पणमस्तु श्रीगुरुचरणार्पणमस्तु।